नमस्कारः। मणिका संस्कृत अभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं त्रयोदशपाठस्य द्वितीयं भागं पठामः। अधोलिखितानि वाक्यानि ध्यानेन पश्यत। ईश्वराय नमः। छात्रेभ्यः स्वस्ति। इन्द्राय स्वाहा। पित्रे स्वधा। एतेषु चतुर्षु वाक्येषु अव्ययचतुष्टयम् अस्ति। एतानि अव्ययानि भवन्ति नमः, स्वस्ति, स्वाहा, स्वधा च। एतेषां चतुर्णाम् अव्ययानां योगे चतुर्थी विभक्तिः भवति इति नियमः अस्ति। अत एव ईश्वराय, छात्रेभ्यः, इन्द्राय, पित्रे इत्यादिषु पदेषु चतुर्थी विभक्तिः अस्ति। अधुना चिन्तयन्तु यत् आकाशवाणीतः संस्कृतकार्यक्रमः प्रस्तूयते। अस्मिन् कार्यक्रमे केचन छात्राः एकस्य आश्रमस्य चित्रणं वर्णयन्ति। यन्त्रे ध्वनिदोषः अस्ति। शब्दः स्पष्टतया न श्रूयते। केचन शब्दाः श्रूयन्ते, केचन न। अतः ये शब्दाः न श्रूयन्ते तान् शब्दान् अनुमानेन पूरयन्तु। आकाशवाण्याः प्रथमम् अस्पष्टं वाक्यम् अस्ति इयम् आकाश। आकाश इति शब्दस्य अनन्तरं किमपि न श्रुतम्। अत्र वाणी इति शब्दः एव भवेत्। अतः वाणी इति शब्दमेव रिक्तस्थाने पूरयामः। सम्पूर्णं वाक्यं भवति इयम् आकाशवाणी इति। अग्रे शृणुमः यत् संस्कृतकार्य प्रस्तूयते। अहो, संस्कृतकार्यक्रमः प्रस्तूयते इति बालकः वदति। अतः रिक्तस्थाने क्रमः इति शब्दं पूरयामः। बालकः अग्रे वदति। अद्य वयं गुरुजनैः आश्रमं प्रविशा। सम्भवतः प्रथमे रिक्तस्थाने सः इति अव्ययम् आगच्छेत्। भवतु, पश्यामः। द्वितीये रिक्तस्थाने मः इति स्यात्। यतः वाक्ये उत्तमपुरुषस्य विषयः अस्ति। प्रविशामः इति उत्तमपुरुषस्य बहुवचने भवति। कथं ज्ञातं यत् वाक्ये उत्तमपुरुषस्य विषयः अस्ति इति? यतः वाक्ये वयम् इति उत्तमपुरुषेण सम्बन्धिपदम् अस्ति। समीचीनम्। तर्हि समग्रं वाक्यं किं जातम् इति पश्यामः। अद्य वयं गुरुजनैः सह आश्रमं प्रविशामः इति वाक्यं भवति। यन्त्रे अग्रे श्रूयते। कथं रम्यं पवित्रं वाता। आम्, एवम्। अत्र तु निश्चयेन वातावरणम् इत्येव उक्तवती बालिका। अतः अत्र वाक्यं भवति कथं रम्यं पवित्रं वातावरणम् इति। अग्रे अस्ति यज्ञध्वनिः श्रूयते। शृण्मः। अत्र रिक्तस्थाने तु य इति एव पूरयामः। यज्ञध्वनिः श्रूयते, शृण्मः इति वाक्यं भवति। इतोपि
आश्रमे किं किं श्रूयते इति श्रोतुं यत्नं कुर्मः। नमः शि, नमः शम्भ च। अत्र रिक्तस्थाने किम् उक्तं स्यात्? सम्यक्तया न श्रुतम्। परन्तु नमः इति शब्दः तु स्पष्टतया श्रुतः। प्रायः रिक्तस्थानयोः मध्ये चतुर्थी विभक्तेः एव पदे आगमिष्यतः। यतः एतस्य भागस्य आरम्भे वयं पठितवन्तः यत् नमः इति अव्ययस्य योगे चतुर्थी विभक्तिः भवति। अतः प्रथमे रिक्तस्थाने शिवाय, द्वितीये रिक्तस्थाने च शम्भवे इति पदं पूरयामः। शम्भुः इति उकारान्तः शब्दः अस्ति, यस्य चतुर्थी एकवचने शम्भवे इति पदं भवति। समग्रं वाक्यं भवति नमः शिवाय, नमः शम्भवे च। अग्रे श्रूयते अग्न स्वाहा, अग्निसोमा स्वाहा, इन्द्र स्वाहा। स्वाहा इति शब्दः तु स्पष्टतया श्रुतः, परन्तु अन्ये शब्दाः स्पष्टतया न श्रुताः। अस्मिन् वाक्ये अपि चतुर्थी विभक्तेः एव पदानि सर्वत्र भविष्यन्ति, यतः पूर्वम् अस्माभिः इदमपि पठितं यत् स्वाहा योगे अपि चतुर्थी विभक्तिः भवति। उत्तमम्, तर्हि वाक्यानि भवन्ति अग्नये स्वाहा, अग्निसोमाय स्वाहा, इन्द्राय स्वाहा। यन्त्रे अग्रे श्रूयते यत् अन्यत्र आचार्यः शिष्ये सदाचारम् उपदिशति। उपदिशति अर्थात् उपदेशं ददाति। यद्यपि उपदिशति इति क्रियापदे दा इति धातुः नास्ति, दा धातोः योगे चतुर्थी विभक्तिः भवति इति वयं पूर्वं पठितवन्तः। अतः अत्र रिक्तस्थाने अपि चतुर्थी विभक्तेः एव पदं भवति। तर्हि वाक्यम् एवं भवति यत् अन्यत्र आचार्यः शिष्येभ्यः सदाचारम् उपदिशति इति। अत्र शिष्येभ्यः इति चतुर्थी विभक्तेः पदम् अस्ति। आचार्यः शिष्येभ्यः उपदेशं ददाति यत् मा कस्मै क्रुध्य। किम् इदं वाक्यं सम्पूर्णम् अस्ति वा? सत्यम्, एतत् वाक्यं सम्पूर्णं, शुद्धं च श्रुतं भवद्भिः। एतस्य वाक्यस्य विषये अस्माभिः किञ्चित् ज्ञातव्यम् अस्ति। वाक्ये क्रियापदं किमस्ति? आम्, एवं, क्रुध्य इति क्रियापदम् अस्ति। किम् वक्तुं शक्नुवन्ति वा? क्रुध्य इत्यत्र कः धातुः, कः च लकारः अस्ति? आम्, समीचीनम्। अत्र क्रुध् धातुः लोट्लकारः च भवति। एकवारं रूपाणि पश्यामः। क्रुध्यतु, क्रुध्यतात्, क्रुध्यताम्, क्रुध्यन्तु इति प्रथमपुरुषः। क्रुध्य, क्रुध्यतात्, क्रुध्यतम्, क्रुध्यता इति मध्यमपुरुषः। क्रुध्यानि, क्रुध्याव, क्रुध्याम इति च उत्तमपुरुषः भवति। क्रुद्ध धातोः योगे अपि चतुर्थी विभक्तिः भवति। अतः एव वाक्ये कस्मै इति चतुर्थी विभक्तेः क्रियापदम् अस्ति।
वाक्यस्य अर्थः भवति यत् कस्यापि कृते क्रोधः न कर्तव्यः इति। आचार्यस्य अग्रिम उपदेशः अस्ति यत् मा सहपाठि ईर्ष्या। अत्र मध्ये किञ्चित् सम्यक्तया न श्रुतम्। केन अक्षरेण पदं पूरणीयं स्यात् इति शङ्का अस्ति। अस्तु, तदपि जानीमः। आदौ वदन्तु, अस्मिन् वाक्ये भवद्भिः किमपि क्रियापदं श्रुतं वा? आम्, सत्यम्। ईर्ष्य इति क्रियापदं श्रुतम्। ईर्ष्य इति क्रियापदम् अपि लोट्लकारस्य मध्यमपुरुषस्य एकवचने भवति। अत्र ईर्ष्य इत्येव धातुः अस्ति। ईर्ष्यधातोः योगे अपि चतुर्थी विभक्तिः भवति। अतः रिक्तस्थाने चतुर्थी विभक्तेः एव क्रियापदं भवति। अस्तु, तर्हि वाक्यम् एवं भवति। मा सहपाठिभ्यः ईर्ष्या इति। सहपाठिभ्यः इति पदं सहपाठिन् इति शब्दस्य चतुर्थी विभक्तेः बहुवचने भवति। आचार्यस्य अग्रिमः उपदेशः अस्ति मा मित्रा द्रुह्य इति। अत्र वदन्तु, अस्मिन् अस्पष्टे वाक्ये किमपि क्रियापदं श्रुतं वा? आम्, एवं। द्रुह्य इति क्रियापदम् अस्ति। अत्र कः धातुः, कः लकारः, कः पुरुषः, किञ्च वचनम्? आम्, सम्यक्। अत्र दृह् इति धातुः, लोट्लकारः, मध्यमपुरुषः, एकवचनं च अस्ति। सर्वदा स्मरन्तु, दृह् धातोः योगे अपि चतुर्थी विभक्तिः भवति। अतः मित्र इति अस्पष्टस्य शब्दस्य स्थाने मित्राय इति पदम् अवगच्छामः। वाक्यम् एवं भवति। मा मित्राय दृह्य इति। अर्थात् मित्रस्य मारणं कर्तुम् इच्छा न कर्तव्या इति। आचार्यस्य उपदेशस्य अग्रिमं वाक्यम् अस्ति यत् मा सज्जनाय असूया इति। अत्र असूया इति क्रियापदम् अस्ति। असूया इति क्रियापदम् असू इति धातोः लोट्लकारस्य मध्यमपुरुषस्य एकवचने भवति। असू धातोः योगे अपि चतुर्थी विभक्तिः एव भवति। अतः एव वाक्ये सज्जनाय इति पदे चतुर्थी विभक्तिः अस्ति। आचार्यः बालकेभ्यः पुनः उपदिशति। धनं दरिद्रे यच्छ इति। अस्मिन् वाक्ये क्रियापदं किमस्ति इति जानन्ति वा? आम्, सम्यक्। अत्र यच्छ इति क्रियापदम् अस्ति। तर्हि वाक्यस्य अस्पष्टं पदं पूरयन्तु। आम्, समीचीनम्। धनं दरिद्रेभ्यः यच्छ इति वाक्यं भवति। दरिद्रेभ्यः इति पदे का विभक्तिः अस्ति? अस्मिन् पदे चतुर्थी विभक्तिः अस्ति। वाक्ये यद्यपि यच्छ इति क्रियापदम् अस्ति, तथापि धातुः तु दा एव अस्ति। एवं वा? तत् कथम्? यतः दा धातोः स्थाने यच्छ इति आदेशः भवति। तदा रूपाणि एवं भवन्ति। यच्छतु, यच्छताम्, यच्छन्तु इति प्रथमपुरुषः, यच्छ, यच्छतं, यच्छता इति मध्यमपुरुषः, यच्छानि, यच्छाव, यच्छाम इति उत्तमपुरुषः।
अतः यच्च इत्यत्र दा धातुः अस्ति इत्येव ज्ञातव्यम्। तस्य योगे च चतुर्थी विभक्तिः भवति। अतः धनं दरिद्रेभ्यः यच्छ इति वाक्यं शुद्धम् अस्ति। आचार्यस्य अग्रिमः उपदेशः श्रूयते यत् सत्कार्याणि देवे रोचन्ते इति। रोचन्ते इत्यत्र ऋच् इति धातुः अस्ति। अतः एतस्य योगे चतुर्थी विभक्तिः भवति। वाक्यं भवति सत्कार्याणि देवेभ्यः रोचन्ते इति। आकाशवाण्यां छात्राः अग्रे वदन्ति यत् तत्र पश्यत महर्षिः आगच्छति, तं नमामः। छात्राः तं नमत। सर्वे छात्राः वदन्ति ऋषिवर नमः। अहो, अत्र नमः इति अव्ययम् अस्ति खलु, अतः अवश्यं चतुर्थी विभक्तिः भवति। तदा वाक्यम् एवं भवति ऋषिवराय नमः इति। अधुना महर्षिः छात्रेभ्यः आशीर्वादं ददाति। युष्मभ्यं स्वस्ति, किमद्य आश्रमं द्रष्टुम् आगताः। पश्यन्तु, वाक्ये स्वस्ति इति अव्ययम् अस्ति। स्वस्ति इति अव्ययस्य योगे चतुर्थी विभक्तिः भवति। अतः एव महर्षिः युष्मभ्यम् इति चतुर्थी विभक्तेः प्रयोगं करोति। सर्वान्ते छात्राः वदन्ति धन्याः वयं भवतः दर्शनेन। अर्थात् भवतः दर्शनं कृत्वा वयं धन्याः सञ्जाताः इति। आकाशवाण्यां छात्राः वदन्ति मध्ये एव विद्युत् अपि गता। तेन आकाशवाणीद्वारा छात्राणां प्रस्तुतिः स्थगिता। अस्माकं एषः गा-भागः अपि समाप्तः। एवं प्रकारेण अस्मिन् प्रकरणे वयं पठितवन्तः यत् नमः, स्वस्ति, स्वाहा, स्वधा इत्यादीनाम् अव्ययानां क्रुद्ध, दृह्, ईर्ष्य, असू इत्यादीनां धातूनां च योगे चतुर्थी विभक्तिः भवति इति। एतावता वयं त्रयोदशपाठस्य द्वितीयं भागं पठितवन्तः। अग्रिमे भागे पुनः मिलामः। धन्यवादः।